य उमामहेश्वरस्तोत्रं नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुत्थराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुविन्द्रसुपूजिताभ्याम् विभूति पाटी विभूतिपाटीर विलपनाभ्याम नम श पार्वतीभ्या शिवाभ्या जगदीशराभ्यां जगत्पतिभा जय विग्रहाभ्याम मुख्यताभ्यामो नम श्या नम शिवाभ्याषाभ्या पंचाक्षर पंजर सृष्टि स्थिति संहृताभ्या नमो नम श्या नम शिवाभ्यातिदराभ्याम अत्यंत आसक्तहृदंबुजा अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्थराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः नमः शङ्करपार्वतीभ्यां नमशिवाभ्यामशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां रदवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्याम् प्राकाशशाङ्काभमुकाम्बुजाभ्यां ताद्जी नमो नमः नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्यां जनार नमो नमः नमः शिवाभ्याम् विषमेक्षणाभ्याम् विषमेक्षणाभ्यां बिल्वच्चदामल्लिकदामभृद्भ्यां शोभावतीशान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयीरक्षणभद्रहृद्भ्याम् समस्तदेवासुरपूजिताभ्यामो नम शंक पार्वतीभ्यामसंध्य शिवपार्वतीभ्या भक्त पटे द्वादशक नरो यहा सर्व सौभाग्यफलाुंते शतायुरान्ते शिवलोकतीीमराचार्य श्री स्तोत्रं संपूर्णं ओम नमः शिवाय